श्रीगुरुभ्यो नमः। ये यथा मां प्रपद्यन्ते तथैव भजाम्यहम् ये यथा माम् प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः ये यथा प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षतः कर्मणां सिद्धिम् क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा
क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा सिद्धिर्भवति धी और भा दोनों महाप्राण है ना ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा स्पीड बोलने के वक्त उच्चारण में गलती नहीं करना है उसमें आप विश्वास है तो ही करो चातुर्वर्ण्यं मया सृष्टं चातुर्वर्ण्यं मया सृष्टं चातुर्वर्ण्यं मया सृष्टं चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः गुणकर्म विभागशः गुणकर्म विभागशः गुणकर्म विभागशः चातुर्वर्ण्यं मया सृष्टं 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 गुणकर्म विभागशः तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् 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 तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः विभागशः विद्यकर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् काङ्क्षन्तः काङ्क्षन्तः कर्मणा सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि माम् विद्यकर्तारमव्ययम् ये यथा मां प्रपद्यन्ते तां सथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः
कामशब्दकर्मणा सिद्धिर्विद्यन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि मा विद्यकर्तारमव्ययम् नमाम कर्माणि लिम्पन्ति नमाम कर्माणि लिम्पन्ति नमे कर्मफलेस्पृहा इति मां योभिजानाति कर्मभिर्न सबध्यते इति मां योभिजानाति कर्मभिर्न सबध्यते इति मां योभिजानाति कर्मभिर्न सबध्यते नमाम कर्माणि लिम्पन्ति नमे कर्मफलेस्पृहा इति मां योभिजानाति कर्मभिर्न सबध्यते मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् नमाम कर्माणि लिम्पन्ति नमे कर्मफलेस्पृहा इति मां योभिजानाति कर्मभिर्न सबध्यते ये यथा मां प्रपद्यन्ते तांश्चैव भजाम्यहम् क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् नमाम् कर्माणि लिम्पन्ति नमे कर्मफले स्वाहा इति मां योभिजानाति कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरुकर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरं कृतम् गुरुकर्मैव तस्मात्त्वम् पूर्वैः पूर्वतरं कृतम्
सर्वमेव तस्मादहं पूर्वे पूर्वतरं कृतम् एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् एवं सबके साथ मिला वो आवाज पूर्वैरपि मुमुक्षुभिः गुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतम् एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पूर्वै नहि पूर्वै पूर्वैरपि मुमुक्षुभिः गुरु कर्मैव तस्मात्त्वं पूर्वैः पूर्वतरं कृतम् नमां कर्माणि लिम्पन्ति नमां कर्माणि लिम्पन्ति मे कर्म फले स्पृहा इति मां योऽभिजानाति कर्मभिः च सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पूर्वकर्मैव तस्मात् पूर्वै पूर्वतरं कृतम् जन्म ये था मां प्रवद्यन्ते तांस्तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः कामसन्तः कर्मणा सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चारुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः महाप्राण बोलते ही नहीं तो क्या करूं भाई, प्रयत्न होनी चाहिए उसमें, नहीं तो नहीं आएगा। विद्याकर्ता, मेरा उच्चारण में गलती हो रही है, विद्याकर्तारम अव्ययम् विद्याकर्तारम अव्ययम् नमां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां योऽपि जानाति कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः पूर्वकर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् किं कर्म किमकर्मेति किं कर्म किमकर्मेति किं कर्म किमकर्मेति किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति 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 कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि कर्म प्रवक्ष्यामि कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे लुभ यज्ञात्वा मोक्ष्यसे शुभात् यज्ञात्वा मोक्ष्यसे शुभात् मोक्ष्यसे शुभात् यज्ञात्वा मोक्ष्यसे शुभात् मोक्ष्यसे भी नहीं मोक्ष्यसे भी नहीं मोक्ष्यसे या दोनों आना चाहिए। हाँ आता है परंतु प्रयत्न नहीं करते। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्
तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः यज्ञात्वा मुनयस् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मोक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्म प्रवक्ष्यामि एक बार सिखाया तो फिर वही दोष करते हैं। कर्म प्रवक्ष्यामि सिखाने गुरु होता है, आगे संयुक्ताक्षर तो पीछे वर्ण गुरु होगा, गुरु होगा तो क्या होता है, कर्म प्रवक्ष्यामि होगा ना। हाँ, इसमें अवधान होनी चाहिए, दूसरी बार वो दोष नहीं हो। कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यं च विकर्मणः कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः पुस्तक हाथ में रखो, आप बोलते हैं या नहीं बोलते पता ही नहीं चलता। परसों ये होने के बाद अभी कल कंटेस्ट देना पड़ेगा ना। हाँ, तो अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्।
कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गमना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् कर्मण्यकर्मयः पश्येत् कर्मण्यकर्मयः पश्येत् कर्मण्यकर्म हाथ में लगा पुस्तक यहाँ दिखता है ना कर्मण्यकर्म कर्मणि अकर्म नहीं कर्मण्यकर्म कर्मण्यकर्म आ गया ना अकर्मणि च कर्म यः अकर्मणि च कर्म यः अकर्मणि च कर्म यः अकर्मणि च कर्म यः कर्मण्यकर्मयः पश्येदकर्मणि च कर्मयः कर्मण्यकर्मयः पश्येदकर्मणि च कर्मयः कर्मण्यकर्मयः पश्येदकर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सबुद्धिमान् मनुष्येषु सबुद्धिमान् मनुष्येषु सबुद्धिमान् सबुद्धिमान् मनुष्येषु सबुद्धिमान् मनुष्येषु सयुक्त कृत्स्नकर्मकृत् सयुक्तः कृत्स्नकर्मकृत् कृत्स्न कृत्स्न तिनोन कृत्स्न सयुक्तः कृत्स्नकर्मकृत् सयुक्तः कृत्स्नकर्मकृत् सयुक्तः कृत्स्नकर्मकृत् सयुक्तः कृत्स्नकर्मकृत् सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् कर्मण्यकर्मयः पश्येदकर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् कर्मण्यकर्मयः पश्येत् कर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् कर्मण्यकर्मयः पश्येत् कर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् किं कर्म किं कर्म पूरा बोलो किं कर्म किं कर्मेति कयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यत्त्वा मोक्ष्यसे शुभा कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यः कर्मयः पश्येत् अकर्माणि च कर्मयः सबुद्धिमान् मनुष्येषु सयुक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः कामसंकल्पवर्जिताः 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 यस्य सर्वे समारम्भाः
कामसंकल्पवर्जिताः यस्य सर्वे समारम्भाः कामसंकल्पवर्जिताः यस्य सर्वे समारम्भाः कामसंकल्पवर्जिताः यस्य सर्वे समारम्भाः कामसंकल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितं बुधाः ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितं बुधाः यस्य सर्वे समारम्भाः कामसंकल्पवर्जिताः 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 ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितं बुधाः बोलना जल्दी फटाफट पहले से 5 श्लोक पूरा बोलो ना। किं कर्म किम कर्मेति मोहिताः तत्ते कर्म क्रमक्ष्यामि यज्ज्वा मोक्षसे शुभाः कर्मणोऽस्यापि बोद्धव्यम् बोद्धव्यम् च विकर्मणः अकर्मणश्च बोद्धव्यम् गहना कर्मणो अकर्मणि च कर्मयः नी दीर्घ नहीं है अकर्मणि च वहां देखो मुझे नहीं देखो त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि
नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः कर्मण्यभिप्रवृत्तोऽपि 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 नैव किञ्चित् करोति सः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः नित्यतृप्तो कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः यस्य सर्वे समारम्भाः सर्वल्पवर्जिता ज्ञानाभिदग्धकर्माणम् समाहुः पण्डितम् मुदा त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानानिदग्धकर्माणम् त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्तेन कर्म प्रवक्ष्यामि यद्यात्वा मोक्ष्यसे शुभात् कर्मणोऽस्यपि बोद्धव्यम् बोद्धव्यम् च विकर्मणः अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृतः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् कर्माहुः पण्डितम् बुधाः कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः ये यथा माम् प्रपद्यन्ते ताम् तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः ताम् चन्तः कर्मणाम् सिद्धिम् यजन्त इव देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमव्ययम् कर्माणि लिम्पन्ति न मे कर्म फले सृहा इति माभ्योऽभिजानाति कर्मभिर्न स बध्यते एवम् ज्ञात्वा कृतम् कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वम् पूर्वै पूर्वतरम् कृतम् किमि कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यदि ज्ञात्वा मोक्ष्यसे शुभात् कर्मणोऽह्यपि बोद्धव्यम् बोद्धव्यम् च विकर्मणः अकर्मणश्च बोद्धव्यम् गहनाकर्मणो गतिः कर्मणि अकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कर्मकृतः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् कर्माहुपण्डितम्बुधाः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः।
एकादश नहीं एकविंशति निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः त्यक्त सर्वपरिग्रहः त्यक्त सर्वपरिग्रहः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म शारीरं केवलं कर्म शारीरं केवलं कर्म शारीरं केवलं कर्म साथ में बोलो मुझे नहीं देखना कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् आवाज मिला शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मात्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मात्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो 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 द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः मम समसिद्धावसिद्धौ च समसिद्धावसिद्धौ च समसिद्धावसिद्धौ च समसिद्धावसिद्धौ च कृत्वापि न निबध्यते कृत्वापि न निबध्यते कृत्वापि न निबध्यते कृत्वापि न निबध्यते समसिद्धावसिद्धौ च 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 कृत्वापि न निबध्यते
यदृच्छालाभसंतुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते यदृच्छालाभसंतुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते यदृच्छालाभसंतुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च निराशीलाशीलचित्तात्मा त्यक्त सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति कल्मषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः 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 यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म समग्रं प्रविलीयते यज्ञायाचरतः कर्म समग्रं प्रविलीयते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः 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 यज्ञायाचरतः कर्म समग्रं प्रविलीयते निराशीलचित्तात्मा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति कल्मिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः उसमें हकार है या नहीं है। तो ब्रह्मार्पणं ब्रह्म हविः बोल रहे ब्रह्मार्पणं ब्रह्म बाद में ह भी है तीन ह है हकार उच्चारण होनी चाहिए ना
ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् विच्छेह आता है, देखिए ब्रह्मा ब्रह्मार्पणं ब्रह्म हवर् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मार्पणं ब्रह्म हवेः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मार्पणं ब्रह्म हवेः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मार्पणं ब्रह्म हवेः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मकर्म समाधिना ब्रह्मकर्म समाधिना ब्रह्मकर्म समाधिना ब्रह्मैव तेन गन्तव्यम् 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 ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना गतसंगस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना यत्रचित्तात्मा त्यक्त्वा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषाम् यदृच्छालाभसन्तुष्टो दिवातीतो विवत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना देवमेवापरे यज्ञम् दैवमेवापरे यज्ञम् दैवमेवापरे यज्ञम् दैवमेवापरे यज्ञम् योगिनः पर्युपासते योगिनः पर्युपासते योगिनः पर्युपासते योगिनः पर्युपासते दैवमेवापरे यज्ञम् योगिनः पर्युपासते दैवमेवापरे यज्ञम् योगिनः पर्युपासते दैवमेवापरे यज्ञम् योगिनः पर्युपासते दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्मा
ग्नावपरे यज्ञम् यज्ञेनैवोपजुह्वते ब्रह्माग्नावपरे यज्ञं ब्रह्मे यज्ञेनैवोपजुह्वति ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुरा ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति कल्विषम् यदच्छालाभसन्तुष्टो धन्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गृहसङ्गस्य मुक्तस्य पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते किं कर्म किमकर्मेति गवयोऽप्यत्र मोहिताः त्यक्त्वादे तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे सुभाकर्मण्योऽपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहनाकर्मणो गतिः कर्मण्यकर्मयः पश्येत कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु संयुक्तः प्रश्नकर्म कृत यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यानाग्निदग्धकर्मारम्भमाहुः पण्डितान्धुरा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीलचरितात्मा यत्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति कल्मिषं यदृक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायादचतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म स
समाधिना देवमेव परे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञाव परे यज्ञं यज्ञेनैव बलुवते ये यथा मां प्रपद्यन्ते तां सदैव भजाम्यहम् मार्तानुवर्तन्ते मनुष्या पार्थ सर्वशः तान् सन्तः कर्मणा सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मा विद्यकर्तारमव्ययम् कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यम् च विकर्मणः अकर्मणश्च बोद्धव्यम् गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु संयुक्तः कृत्स्नकर्मकृतः यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानानिलब्धकर्माणन्तमाहुः पण्डितम् बुधाः त्यक्त्वा कर्मबलासङ्गम् नित्यलुप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः सर्वपरिग्रहः शारीरम् केवलम् कर्म कुर्वन्नाप्नोति कल्मिषम् यदृच्छालावसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च मृत्वापि न निबध्यते सर्वस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञाचरतः कर्म समग्रम् प्रतिलीयते ब्रह्मार्पणम् ब्रह्मभिः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना देवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञम् यज्ञेनैवोपजुह्वते